उद्धरेत आत्मनात्मानं नात्मानमोसादयेत् आत्मैव हि आत्मनो बन्धु आत्मैव रिपुरात्मनः. I repeat again. उद्धरेत आत्मनात्मानं नात्मानमोसादयेत् आत्मैव हि आत्मनो बन्धु आत्मैव रिपुरात्मनः. यत् करोषि यदश्नासि यज्जीवोषि ददासि यत् तपस्यसि कौन्तेय तद्कुरुष्व मदर्पणम्. यत् करोषि यद् अश्नासि यद् जीवोषि ददासि यत् तपस्यसि कौन्तेय तद्कुरुष्व मदर्पणम्. Thank you one and all. ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते. उद्धरेत् आत्मनात्मानं नात्मानमसादयेत् आत्मैव हि आत्मनो बन्धुः आत्मैव रिपुरात्मनः. Thank you.